वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते प्रथमतः सर्वेषां स्वागतं व्याहरामि। अहं एसएलपी आञ्जनेय शर्मा। अद्य कार्यमनुभवन् हि कार्यी निमित्ततया नाश्रीयते इति परिभाषाम् अध्यापयामि। तत्र प्रारंभे पाठस्य मुख्याः अंशाः ये वर्तन्ते तान् सूचयामि। अवतारिकाग्रन्थः, अवतारिकाग्रन्थविवरणम्, अस्याः परिभाषायाः स्थण्डिला शयितरिव्रते इत्यत्र शयितरि इति निर्देशः ज्ञापकः, कार्यमनुभवन् इति दलप्रयोजनं, वस्तुतः अस्याः परिभाषायाः ज्ञापकापेक्षा नास्ति। इयं परिभाषा तत्र कार्यमनुभवन् इति कार्यविशेषण आवश्यकता च दुर्वचने चीति सूत्रभाष्ये ध्वनिता। एते अंशाः मुख्यतया भवन्ति। प्रसंगानुसारेण प्रसंगवशात् ये अन्ये विषयाः अपेक्षिताः भवन्ति तान् अपि प्रस्तोष्यामि। उभयगतिरिह भवति इति परिभाषा अस्माभिः अधीता। तत्र व्याकरणशास्त्रे कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायम् उल्लङ्घ्यापि क्वचित् कृत्रिमाकृत्रिमयोः उभयोरपि ग्रहणं भवति, क्वचित् कृत्रिमस्यैव ग्रहणं भवति, क्वचित् अकृत्रिमस्यैव ग्रहणं भवति इत्येतादृश वैचित्र्यं लक्ष्यानुसारि भाष्यकारादि व्याख्यानानुसारेणैव ज्ञातव्यम् इत्यंशः अस्माभिः पूर्वपाठे सम्यक् ज्ञातः। इदानीं कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रयेते इति परिभाषा विषये कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रयेते इति परिभाषां ज्ञातुं प्रयतामहे। तत्र मूले अवतरणम् एवमस्ति। ननु अध्येता शयिता इत्यादौ इङ् शीङोः ङित्वात् गुणनिषेधः स्यात्। अत आह कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति। एवम् अवतारिकाग्रन्थः दृश्यते। तत्र अध्येता इति एकं रूपं, शयिता इति एकं रूपं, एवम् इङ् शीङोर्ङित्वात् गुणनिषेधः इति केचन अंशाः, अपरिचिताः अंशाः तत्र निर्दिष्टाः वर्तन्ते इति कृत्वा क्रमशः उपपादयामि। तत्र अध्येता शयिता इति रूपसिद्धिः कथम् इत्युक्ते अधिपूर्वकात् इङ् अध्ययने इति धातोः तृच् प्रत्यये अधि इ तृ इति जाते सार्वधातुकार्धधातुकयोः इति सूत्रेण धातोः इकारस्य गुणे एकारे अधि एतृ इति जाते इको एणचि सूत्रेण यणादेशे अध्येतृ अनन्तरं सुबन्तप्रक्रियया अध्येता इति रूपं भवति। एवं शीङ् धातोः, शीङ् स्वप्ने इति धातोः तृच् प्रत्यये तस्य इडागमे शी ईतृ इत्यवस्थायां सार्वधातुकार्धधातुकयोः इति सूत्रेण धातोः ईकारस्य गुणे एकारे तस्य ऐ आदेशे शयितृ इति जाते सुबन्तप्रक्रियया अथवा शब्दाधिकार प्रक्रियया शयिता इति रूपं भवति इति स्थितिः। परन्तु अधि इ तृ शी तृ इत्यवस्थायाम् इङ् अध्ययने शीङ् स्वप्ने इति धात्वोः ङत्वात् किङ् इति च इति सूत्रेण गुणनिषेधः प्राप्नोति। कथं सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः प्रवर्तते इति शंका वर्तते। तादृश शंका उपपादनाय अत्र अन्यदपि किञ्चित् पश्यामः।
इदानीं किङिति च इति गुणनिषेधकं सूत्रं सार्वधातुकार्धधातुकयोः इति पुगन्तलघूपधस्य च इति च गुणविधायकसूत्रे किङिति च इति तु गुणनिषेधकं सूत्रं तत्र किङिति इति निमित्तसप्तमी इति तत्र वार्तिककारोपि तन्निमित्तग्रहणं कर्तव्यम् इति च उक्तवान् तद्विषये किञ्चित् अस्माभिः ज्ञातं चेत् प्रकृते शङ्कायाः उपपादनं सम्यक् ज्ञातुं शक्यते। इदानीं छिद् धातोः निष्ठा तप्रत्यये छिद् ता इति भवति। एवं तवतु प्रत्यये छिद् तावत् एवं भिदधातोरपि भिद् ता एवं तवतु प्रत्यये भिद् तावत् इत्यादौ पुगन्तलघूपधस्य च इति गुणः प्राप्नोति तस्य किङिति च इति सूत्रेण निषेधे अनन्तरं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण निष्ठातकारस्य धातु दकारस्य च नकारादेशे छिन्नः भिन्नः छिन्नवान् भिन्नवान् इत्यादि रूपाणि भवन्ति इति स्थितिः। परन्तु तत्र गुणनिषेधप्रवृत्त्यर्थं किङिति च इत्यत्र तन्निमित्तग्रहणं कर्तव्यम् इति अथवा तत्र निमित्तार्थकसप्तमी स्वीकर्तव्या इति च तत्र भाष्ये उक्तं। तत्र किमर्थम् इत्युक्ते किङिति इति यदि परसप्तमी किङिति परे इकः गुणवृद्धि न भवतः इत्यर्थो भवति किङिति च इति सूत्रस्य। छिद् ता इत्यत्र कित् प्रत्ययः परः वर्तते परन्तु छिद् धातोः परः वर्तते। छिद् इत्यत्र यस्य इकारस्य स्थाने गुणः प्राप्नोति तस्य इकारस्य कित् प्रत्ययः परतया नास्ति। अतः तत्र किङिति च इति सूत्रेण गुणनिषेधः न प्राप्नोति परसप्तम्याश्रयणे इति कृत्वा तत्र गुणनिषेधप्रवृत्त्यर्थं किङिति च इत्यत्र तन्निमित्तग्रहणं कर्तव्यम् अथवा निमित्तार्थकसप्तमी स्वीकर्तव्या इति तत्र भाष्ये उक्तं। तच्च निमित्तम् इदानीं किङिन्निमित्ते गुणवृद्धि नस्तः इति अर्थः भवति। इदानीं किङित् निमित्तकत्वं किं तन्निमित्तम् इत्युक्ते प्रायशः लोके अस्माभिः निमित्तशब्देन घटविषये दर्शने कुलालादिः दण्डचक्रादिः निमित्तम् इति मूर्त् उपादानकारणम् इति वा समवायकारणम् इति वा उच्यते। इदानीं तत्र निमित्तपदेन कीदृशकारणम् इत्युक्ते तत्र शास्त्रीयव्यवहारदृष्ट्या न अत्र निमित्तपदेन सकलकारणानां ग्रहणं भवति। विशिष्य निमित्तकार सप्तम्यन्तपदबोध्यस्यैव निमित्तत्वेन ग्रहणम् इति कथने प्रमाणं किमपि विनिगमकं किमपि नास्ति। अतः अत्र किं कर्तव्यं सर्वविध निमित्तानां समवायकारणस्य वा असमवायकारणस्य वा निमित्तकारणस्य वा सर्वस्यापि ग्रहणं भवति। तथा च इदानीं शी ईतृ अधि इ तृ इत्यत्र तृच् प्रत्ययः यथा गुणनिमित्तं भवति तथैव इङ् शीङादि धातवोपि गुणनिमित्तं भवन्ति इति अस्माभिः प्रथमतः ग्राह्यं। तथा च अध्येता शयिता इत्यादौ अधि इ ता अथवा तृ शी तृ इत्यवस्थायाम् इङ् अध्ययने शीङ् स्वप्ने इति धात्वोः ङित्वात् एतौ द्वौ धातु अपि गुणं प्रति निमित्तं भवतः। अतः सार्वधातुकार्धधातुकयोः इति प्राप्तस्य गुणस्य किङिति च इति सूत्रेण निषेधः प्राप्नोति। यतः अयं गुणः किं ङिन्निमित्तको जातः। अतः शीङ् धातुः इङ् अध्ययने इति धातुः अपि गुणस्य निमित्तम् उद्देश्यभूतं सत् निमित्तं भवति। अतः उद्देश्यविधया निमित्तं जातमिति कृत्वा ङिन्निमित्तः गुणः
अयं भवतीति किङिति च इति सूत्रेण निषेधः प्राप्नोति। स च नेष्टः एतदनिष्टवारणाय अवतारिता एषा परिभाषा कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति। अत्र इदानीं परिभाषार्थः अवतारिका ग्रन्थोक्त शंका समाधानं च इदानीं द्रष्टव्यम् अस्माभिः। तत्र प्रथमतः पदानाम् अर्थं पश्यामः। कार्यम् अनुभवन् इत्युक्ते सूत्रविहित आदेशादिकं कार्यं यः स्वीकरोति तादृशः कार्यम् अनुभवन्। कार्ये इत्युक्ते कार्यभाक् स्थानी कार्यितया सूत्रे निर्दिष्टः कार्यीति शब्देन गृह्यते। तथा च कार्यितया सूत्रे निर्दिष्टः सूत्रविहित आदेशादिकं कार्यम् अनुभवन् कार्ये निमित्ततया न परिगण्यते। सूत्रविहित आदेशादिकं कार्यम् अननुभवन् कार्ये तु कार्यितया सूत्रे निर्दिष्टोपि निमित्ततया परिगण्यते इति परिभाषायाः अर्थः। तत्र सार्वधातुकार्धधातुकयोः इति सूत्रस्य अर्थः कः? इगन्तस्याङ्गस्य गुणस्यात् सार्वधातुके आर्धधातुके च परे इति। तत्र इगन्ताङ्गं कार्यितया सूत्रे निर्दिष्टं सूत्रे। इदानीं लक्ष्ये यदा गच्छामः अधि ईतृ शि ईतृ इत्यादौ इ शि इति इगन्ताङ्गं कार्यि भवति। कार्यम् अनुभवदपि भवति। यतोहि इ शि इत्येव गुणमपि प्राप्नोति खलु। गुणरूपं कार्यम् अनुभवति। अतः तत् इगन्ताङ्गं किङिति च इति गुणनिषेधे निमित्ततया न परिगण्यते। अतः किङिति च इति गुणनिषेधो न भवति, किन्तु सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः भवत्येव। तेन अध्येता शयिता इति रूपं निश्शङ्कं सिद्ध्यत्येव इति एतावत्पर्यन्तं पर्यवसितो अर्थः। इदानीं एषा परिभाषा ज्ञापकसिद्धा परिभाषा। स्थण्डिला छैतरिव्रते इति सूत्रे शयितरि इति निर्देशः अस्याः परिभाषायाः ज्ञापकः। इदानीं यदि कार्ये निमित्ततया नाश्रीयते इति यदि नियमः नास्ति, एषा परिभाषा नास्ति, तदा शीङ् धातोः तृच् प्रत्यये प्रथमतः एवं स्वीकुर्मः। पूर्वम् अत्र शयितरि इति निर्देशः पाणिनिना कृतः। तत् कथं भवति? शीङ् धातोः तृच् प्रत्यये अनन्तरम् इडागमे धातोः गुणे अयादेशे च शयितृ इति जाते सप्तमी विभक्तौ एकवचने ङि प्रत्यये शयितरि इति भवति इति स्थितिः। परन्तु शीङ् धातोः कार्यत्वेपि निमित्तत्वेन आश्रयणात् किङिति च इति ङिन्निमित्तके गुणनिषेधे शयितरि इति गुण अयादेश घटितः पाणिनेः प्रयोगः अनुपपन्नः स्यात् यदि एषा परिभाषा नास्ति। अनुपपन्नः एवं अनुपपन्नः सन् ज्ञापयति कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति। प्रकृते शयितरि इति प्रयोगे शी इति कार्यमनुभवन् अर्थात सूत्रविहित आदेशादिकं गुणाद्यादेशादिकं कार्यम् अनुभवन् कार्ये। अतः तस्य निमित्तत्वेन अनाश्रयणात् अत्र किङिति च इति निषेधो न भवति। किङिति च इति ङिन्निमित्तकः गुणनिषेधः न भवति, किन्तु गुणः भवत्येव इति शयितरि इति प्रयोगः उपपन्न एव भवति। अन्यत्र फलन्तु अध्येता शयिता इत्यादौ गुणनिषेधाभावः ङिन्निमित्तक गुणनिषेध अभावः तथा च गुणसिद्धिः
तेन अध्येता शयिता इत्यादि इष्टरूपसिद्धिः फलम्। एतदेव उक्तं मूले स्थण्डिलाच्छयितरिव्रते इति निर्देशश्च अस्याः ज्ञापकः इति। इदानीं किङिति च इत्यत्र किमर्थं निमित्तसप्तमी कुतः परसप्तमी न इति शंका वर्तते। तत् किञ्चित् विस्तरेण पश्यामः। तत्र किङिति च इति सूत्रे किमर्थं निमित्तसप्तमी स्वीकार्या, परसप्तमी एव भवतु, तत्र तेन बाधः कोऽपि न भवति इति अत्र शङ्कितुः अभिप्रायः। तत्र उपपादनम् एवं त्रासी गुरुधि क्षिपेः कुनुः इत्यत्र कुनु प्रत्ययः विहितः, तत्र क्यत्वं च पाणिनिना आयोजितं। क्यत्वं तत्र कुनु प्रत्यये क्यत्वं संयोजितं। किमर्थं क्यत्वं कृतम् इत्युक्ते गुरुधुनुः क्षिप्नुः इत्यादौ किङिति च इति गुणनिषेधार्थं क्यत्वं तत्र निर्दिष्टं पाणिनिना। परन्तु गृध् नु क्षिप् नु इत्यत्र इकारस्य कित् प्रत्ययपरत्वं नास्ति, अतः तत् क्यत्वं व्यर्थमेव भवति। अतः तत्र गुणस्य प्राप्तिः वा गुणनिषेधस्य प्राप्तिः वा नास्ति, अतः क्यत्वं व्यर्थं सत् ज्ञापयति येन नाव्यवधानं तेन व्यवहितेपि इति ज्ञापयति। इत्युक्ते गुणवृद्धिनिमित्तक प्रत्ययेतर हला इत्युक्ते हला एकवर्णेन गुणवृद्धिनिमित्तक प्रत्ययेतरेण हला एकवर्णेन व्यवधानेपि निषेध प्रवृत्तिः भवति इति अस्माभिः ज्ञातुं शक्यते। एतत् ज्ञापितेन वचनेन येदनाव्यवधानं तेन व्यवहितेपि इति वचनेन एवं ज्ञातुम् एकवर्णव्यवधाने सत्यपि भवितुमर्हति का तत् कार्यं भवति इति। तथा च छिन्न इत्यादौ कः प्रत्ययस्य च मध्ये दकारेण व्यवधानेपि किङिति च इति निषेधः भवत्येव। तेन अस्माकम् इष्टसिद्धिः भवति। तथा च किङिति च इत्यत्र परसप्तम्याश्रयणेपि न कोऽपि दोषः इति अध्येता इत्यादौ दोषाभावेन परिभाषायाः आवश्यकता नास्ति इति शंका वर्तते। अत्रेदं समाधानम्। अध्येता इत्यादौ परसप्तम्याश्रयणेन कार्ये संजातेपि अरिरिषति इत्यादौ न भवति, इष्टसिद्धिर्न भवति। तदर्थं परिभाषा आश्रयणीयैव इति वक्ष्यमाण ग्रन्थस्य सारः। तत्र रुगतौ इति धातुः, रुधातुः सन् प्रत्यये स्मिपूङ् रञ्ज्वशां सनि इति सूत्रेण ईडागमो भवति। तत्र स्मिपूङ् रञ्ज्वशां सनि इत्यस्य अर्थ एभ्यः परस्य सनः ईडागमः स्यात् इति। तत्र धातोः ईडागमे रु ईसा इति स्थिते। इदानीम् अत्र संज्ञोः इति सूत्रेण द्वित्वं प्राप्नोति, संज्ञोः इति सूत्रेण द्वित्वमपि प्राप्नोति, सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणश्च प्राप्नोति। गुणः नाम अजादेशः, ऋकारस्य अचः स्थाने आदेशः गुणः स च प्राप्नोति। द्वयोः प्राप्तौ द्विर्वचनेचि द्वित्वनिमित्ते अचि परे अचः आदेशो न भवति इति सूत्रेण गुणनिषेधात् पूर्वं गुणाभावे किं भवति, ऋशब्दस्यैव द्वित्वं भवति। रुरु ईसा इत्यत्र पूर्वभागस्य अभ्याससंज्ञायां
तत्र च ऋकारस्य उरत् इति सूत्रेण अकारे तस्य उरण्रपरः सूत्रेण रपरत्वे अर् ऋ इसा इति जाते हलादिशेषे दीर्घे अ रु इसा इत्यवस्थायाम् उत्तरखण्डे ऋकारस्य गुणे रपरत्वे च अ अर् इसा इति स्थिते सवर्णदीर्घे सनः सस्य षत्वे आरिष इति जाते तस्य धातुत्वे लटि तिपि शपि पूर्वरूपे आरिषति इति अनिष्टरूप प्रसंगः। यदि एषा परिभाषा नास्ति तदा आरिषति इति अनिष्टरूप प्रसंगः। परन्तु अत्र अस्माकम् इष्टरूपं किम्? अरिरिषति इति रूपम् इष्टम्। इत्युक्ते तत्र द्विर्वचने चीत्यनेन पूर्वं गुणनिषेधः अपेक्षितः, पूर्वं गुणनिषेधे अनन्तरं रुधातोः सनि स्मिपूङ् रञ्जुसां सनि इति सूत्रेण स्मिपूङ् रञ्जुसां सनि इति सूत्रेण इडागमे रु इसा इति स्थितौ द्विर्वचने ची इति निषेधात् इत्युक्ते अजादेश निषेधात् गुणनिषेधात् पूर्वं गुणाभावे ऋशब्दस्य द्वित्वे रु रु इसा इति जाते तत्र पूर्वभागस्य अभ्याससंज्ञायां तत्र च ऋकारस्य उरत् इति सूत्रेण अकारादेशे उरण्रपरः सूत्रेण रपरत्वे अर् रु इसा इति जाते हलादिशेषे आरु इसा इत्यवस्थायाम् उत्तरखण्डे ऋकारस्य गुणे रपरत्वे च अ अर् इसा इति जाते सवर्णदीर्घे सनः सस्य षत्वे आरिष इति जाते इदानीं तस्य धातुत्वे लटि तिपि शपि पूर्वरूपे आरिष अति अतो गुणे पररूपे आरिषति इति अनिष्टरूपापत्तिः। वस्तुतः तत्र किम् अपेक्षितम्? अरिरिषति इत्यपेक्षितम्। रु ईसा इत्यवस्थायां द्विर्वचने ची इति यदि न प्रवर्तेत तथा पूर्वमेव गुणे अर् इसा इति जाते अर्रिसा इति जाते अजादेर्द्वितीयस्य इत्यनेन रिस् इत्यस्य द्वित्वे अरिरिषति इति इष्टरूपसिद्धिर्भवति। परन्तु इदानीं कार्यमनुभवन्धिकारी इति ना परिभाषा नास्ति। अतः द्विर्वचने चीति निषेधे गुणाभावे आरिषति इति अनिष्टरूपापत्तिः। तद्वारणाय परिभाषा आवश्यिका एव। परिभाषायाम् अङ्गीकृतायां तु रु ईसा इत्यवस्थायां संज्ञोः इत्यस्य षष्ठीत्वात् रु ईसा इति समुदायस्यैव द्वित्वकार्यत्वात् तदन्तर्गतस्य ईसा इत्यस्य उक्तपरिभाषया निमित्तत्वाभावात् द्विर्वचने ची इत्यस्य अप्रवृत्त्या द्वित्वात् पूर्वं सार्वधातुकार्धधातुकयोः इति गुणे अरिसा इति जाते तत्र अजादेर्द्वितीयस्य इति रिस् इत्यस्य द्वित्वे अभ्यासादिकार्येषु अरिरिषति इति इष्टसिद्धिः भवति। अत्र एकः अंशः ज्ञातव्यः। संज्ञोः इत्यस्य षष्ठ्यन्तत्वात् इति उक्तं। तस्य अर्थः सन्नन्तस्य यङन्तस्य च द्वे स्तः द्वित्वं भवति इत्यर्थः। तत्र संज्ञोः इति षष्ठ्यन्तम् अतः कार्ये द्वित्वरूप कार्यम् अनुभवति सन्नन्तं सर्वं यङन्तं सर्वम् अतः तत् कार्ये भवति। तदन्तर्गतस्य निमित्ततया ग्रहणं न भवति इति तस्य भावः। संज्ञोः इति
किमर्थं षष्ठ्यन्ततया स्वीक्रियते सप्तम्यन्तत एव भवतु इति चेत् तत्र व्याख्यातृभिः उच्यते एतदनन्तरं चङि इति एकं सूत्रमस्ति। यदि चङि इति तु सप्तम्यन्तमेव, तदपि सूत्रं द्वित्वविधायकं। यदि संज्ञोः इत्यपि सप्तम्यन्तं तदा लाघवात् सन्यङ्चङ्क्षु इति एकसूत्रेमेव कुर्यात् पाणिनिः। तथा अकरणात् ज्ञायते संज्ञोः इति षष्ठ्यन्तं कार्यबोधकम् इति। इदानीं रु इसा इत्यत्र किं जातं? रु इसा इति सर्वं सन्नन्तं द्वित्वरूप कार्यभाक् भवति, कार्यी भवति। अतः तत्र विद्यमानः इकारः निमित्तत्वेन द्वित्वनिमित्तत्वेन नाश्रीयते। आश्रयणाभावे द्विर्वचने चेति न भवति। तथा च सार्वधातुकार्धधातुकोः इति गुणः भवति, तेन अरिरिषति इति इष्टरूपं सिद्ध्यति। अयमेव अंशः सिद्धान्तकौमुद्याम् अपि सन्नन्तप्रकरणे स्मिपूङ्रञ्जुषां सनि इति सूत्रे अरिरिषति इति उदाहृत्य तत्र उक्तम् इह रिस् शब्दस्य द्वित्वम्। इस् इति सनः अवयवः कार्यभागिति कार्यिणो निमित्तत्व अयोगात् द्विर्वचने चीति न प्रवर्तते इति सिद्धान्तकौमुद्यां लिखितञ्च वर्तते। इदानीम् अत्र कार्यमनुभवन् कार्यी इति अस्माभिः कार्यी इत्यस्य कार्यमनुभवन् इति विशेषणमपि दत्तं। किमर्थं तादृशदलं तत्र निवेशितम् इति तस्य प्रयोजनं किञ्चित् पश्यामः। यद्यपि कार्ये निमित्ततया नाश्रीयते इत्येतन्मात्रकथनेनैव अरिरिषति इत्यादि सिद्ध्यति। एवं पूर्वम् अध्येता शयिता इत्याद्यपि सिद्ध्यति। तथापि ऊर्नु न विशति इति इत्यादि सिद्धये कार्यमनुभवन् इत्यंशः परिभाषायां निवेशनीयः। ऊर्नु न विशति इत्युक्ते तत्र ऊर्नुय् धातोः सन्नन्तं रूपं, तत्र नुशब्दस्य द्वित्वं भवति। द्वित्वे अभ्यासे उकारघटितरूपम् अपेक्षितम्, अभ्यासे अकारघटितरूपं तु असाधु। एतत् मनसि ऊर्न न विशति इति तु असाधु। ऊर्नु न विशति इति अभ्यासे उकारघटितरूपम् अपेक्षितम्, इदं मनसि धारणीयम्। ऊर्नु न विशति इत्यादि सिद्धये कार्यमनुभवन् इत्यंशः परिभाषायां निवेशनीयः। अन्यथा संज्ञोः इत्यत्र षष्ठीनिर्देशात् सन्नन्तस्य द्वित्वकार्यत्वेन इस् इत्यस्य अनया परिभाषया द्वित्वनिमित्तत्व निषेधात् द्विर्वचने ची इति निषेधाप्राप्त्या द्वित्वात् पराक् गुणे, द्वित्वात् प्रागेव गुणे इत्युक्ते ऊर्नु इसा इत्यत्र नुशब्दस्य द्वित्वात् प्रागेव गुणे ओकारे अवादेशे इदानीम् ओर्नौ इसा इति जातं। तत्र इदानीं द्वित्वं नौ शब्दस्य द्वित्वे अजादेर्द्वितीयस्य इत्यनेन द्वित्वे अभ्यासे उकार अघटितस्य अनिष्टरूपस्य आपत्तिः, उकार घटितस्य इष्टस्य रूपस्य अनापत्तिश्च। कार्यमनुभवन् इत्यंश निवेशे तु न दोषः। इह नु शब्दस्यैव द्वितीयैकाच्त्वात् द्वित्वविषयतया कार्यत्वेन इस् इत्यस्य द्वित्व अविषयत्वेन इत्युक्ते द्वित्वकार्य अभाक्त्वेन प्रकृतपरिभाषया निमित्तत्वनिषेधाभावात् द्विर्वचनेचि इति निषेधस्य सुस्थत्वात् पूर्वं अजादेशो न भवति, पूर्वं द्वित्वं भवति। नुशब्दस्य द्वित्वं नूनु इसा, अनन्तरम् उत्तरखण्डस्य गुणे अवादेशे ऊर्नु न विशति इति इष्टसिद्धिर्भवति।
कार्यमनुभवन् इति दल अभावे तु तत्र इष्टरूपसिद्धिः न स्यात्। परिभाषेयं कार्यम् अनुभवत एव कार्यिणः निमित्तत्वाभावं बोधयति। ऊर्नु न विशति इत्यत्र तु संप्रत्ययः द्वित्वं न अनुभवति। अतः तादृशः सन् संज्ञोः इति षष्ठी निर्देशात् नाममात्रेण कार्ये भवन्नपि निमित्ततया आश्रितो भवत्येव। कुतः? कार्यानुभवितृत्व अभावात्। एतदेवोक्तं मूले ऊर्नु न विशति इत्यादि सिद्धये कार्यमनुभवन् इति। अत्र हि द्विर्वचने चीति नुशब्दस्य द्वित्वम्, अन्यथा संज्ञोः इत्यस्य षष्ठ्यन्तत्वात् सन्नन्तस्य कार्यत्वेन इसो द्वित्वनिमित्तत्वाभावात् तत्प्रवृत्तिः न स्यात् इति। इदानीं वस्तुतस्तु अस्याः परिभाषायाः कृते ज्ञापकान्वेषणापेक्षैव नास्ति। यतः समवायिकारणनिमित्तकारणयोः मिथो भेदः सकललोकशास्त्रप्रसिद्धः वर्तते। कारणं त्रिविधं, समवायिकारणम् असमवायिकारणं निमित्तकारणं चेति। इदानीं घटं प्रति कपालः समवायिकारणं, कपालद्वयसंयोगः असमवायिकारणं, दण्डचक्रादिकं कुम्भकारादयोपि निमित्तकारणं भवन्ति तेषां न्यायवैशेषिकाद्यनुसारेण। इत्थं तथा ते कदापि समवायिकारणं निमित्तकारणत्वेन निमित्तकारणं समवायिकारणत्वेन वा नैव गृह्णन्ति। अतः समवायिनिमित्तयोर्भेदः सर्वेषु दर्शनादिशास्त्रेषु प्रसिद्धः। घटं प्रति मृत्तिका अथवा कपालो वा समवायिकारणं, कुम्भकारादयः निमित्तकारणम् इति लोके सर्वत्र प्रसिद्धमेव। वेदान्तनः अथवा सांख्यादयः वदन्ति घटं प्रति समवायिकारण असमवायिकारणादि व्यवस्थां ते न स्वीकुर्वन्ति। ते वदन्ति मृत्तिका उपादानकारणं, तद्भिन्नाः अन्येपि कार्य अन्वयिकारणं सर्वम् उपादानकारणम्, अनन्वयिकारणं सर्वं निमित्तकारणम् इति। तथा च तदृष्ट्या अपि उपादानकारणं वा निमित्तकारणं वा एकमेव इति कदापि ते न वर्णयन्ति। इत्थम् उपादानकारणम् अथवा समवायिकारणं निमित्तकारणतया नाश्रीयते इति वचनं यथा न अपूर्वं स्वतःसिद्धमेव, तथैव एषा परिभाषापि स्वतःसिद्धैव लोकन्यायसिद्धैव। एतदर्थं ज्ञापकान्वेषण अपेक्षा नास्ति इति प्रघट्टकस्य भावः। अतएव परिभाषायां प्रसिद्ध्यर्थद्योतकः हि शब्दः प्रयुक्तः। एतदेव उक्तं मूले। वस्तुतः समवायिकारणनिमित्तकारणयोर्भेदस्य सकललोकतन्त्रप्रसिद्धतया तस्य समवायिकारणस्य निमित्तकारणत्वेन आश्रयेण अभावेन नैषा ज्ञापकसाध्या। अतएव हि प्रयुक्तः, हि शब्दः इत्यर्थः। सः हि समवायिकारणस्य निमित्तकारणत्वेन अनाश्रयणे हेतोः प्रसिद्धत्वं द्योतयति इति तत्त्वम् इति मूले परिभाषाशेखरेपि अयमेव अर्थः स्पष्टतया लिखितः वर्तते। कार्ये निमित्ततया नाश्रीयते इत्यंश एव लोकतन्त्रसिद्धः। कार्यमनुभवन् कार्ये इति यदा कार्यमनुभवन् इति विशेषणविशिष्टः तु लोकतन्त्रसिद्धो न, तत्र किमपि प्रमाणान्तरम् अपेक्षितं। कार्यमनुभवन् इत्यंशस्तु प्रमाणम् अपेक्षते एव। तत्र किं प्रमाणम् इति चेत् एवं द्विर्वचने ची इति सूत्रे अचि इत्यस्य जेघ्रीयते देध्मीयते इति महाभाष्यकार प्रदत्तेन प्रत्युदाहरणेन कार्यमनुभवन् इत्यंश विशिष्टा एषा परिभाषा ध्वनिता। तद्भाष्यमेव अत्र प्रमाणम्। अत्र परिभाषायाम् अपि प्रमाणं भवितुमर्हति, परिभाषायाम् एतादृश विशेषणदानेपि प्रमाणं भवितुमर्हति। तत्र अज्ग्रहणं तु दुर्वचने चीति सूत्रे अज्ग्रहणं ज्ञापकं रूपस्थानिवद्भावस्य।
द्विर्वचने चीति सूत्रं सामान्यतः कौमुद्यां द्वित्वनिमित्ते अचिपरे अच आदेशो न स्यादिति तत्र व्याख्यायते, परन्तु द्वित्वनिमित्ते अचिपरे आदेशः स्थानिवद्रूपं लभते इति रूपस्थानिवद्भावः। यथा तृज्वत् कुरोष्टुः इत्यत्र तृज्वद्रूपं प्राप्नोति इत्युच्यते। अत्र स्थानि का द्वित्वनिमित्ते अचिपरे अजादेशो भवति, जातः अजादेशः स्थानिवद्रूपं प्राप्नोति इति तद्वार्तिकस्य अर्थः। यदयम् अजिग्रहणं करोति तद् ज्ञापयति आचार्यः रूपं स्थानिवद्भवति, स्थानिवद्रूपं भवति इति। कथं कृत्वा ज्ञापकम्? अजिग्रहणस्य एतत् प्रयोजनम् इह मा भूत् जेघ्रीयते देध्मीयते, घराधातोः यङ् प्रत्यये घ्रा या इति स्थिते ईघ्राधमोः इति सूत्रेण ईकार धातोः ईकारादेशे धातोः आकारस्य ईकारे घ्री या इति जाते, अनन्तरं संयङ्गोः सूत्रेण द्वित्वे घ्री घ्री या, अनन्तरं अभ्यासादिकार्येषु अभ्यास इकारस्य गुणे एकारे जे घ्रीयते एवं धमाधातोः देध्मीयते इति रूपं भवति। तत्र अजिग्रहण अचि इति उक्तत्वात् अत्र द्विर्वचने चीति न भवति, पूर्वं घ्री इति तथैव भवति। अन्यथा किं स्यात्? द्वित्वनिमित्ते अजिग्रहणं नास्ति चेत् द्वित्वनिमित्ते यस्मिन् कस्मिन् वर्णे परे अजादेशो न भवति इत्युक्ते पूर्वं ईघ्राधमोः न स्यात्। ईघ्राधमोः न भवति चेत् प्रथमं द्वित्वं भवति, घ्राघ्रा जाघ्रायते इत्यादि अनिष्टरूपं किमपि स्यात्। अतः तद्वारणार्थम् अचि इति निर्दिष्टम्। अत्र अचि परः नास्ति, यङ् हल्लेव परः वर्तते इति कृत्वा इदं सूत्रं न प्रवर्तते इति तदर्थ अजिग्रहण प्रयोजनम् उक्तं भाष्ये। यदि रूपं स्थानिवत् इति ततः अजिग्रहणम् अर्थवत् भवति। अथ हि कार्यं न अर्थः अजिग्रहणेन भवत्येव तत्र द्विर्वचनं। तत्र कार्यं किं? स्थानिवत् कार्यं भवति इत्युक्ते स्थानिवत् कार्यं द्वित्वरूपकार्यम् अनन्तरमपि भवति। तत्र अजिग्रहणे सति वा असति वा तत्र विशेषः कोऽपि नास्ति। अतः रूपस्थानिवद्भावे स्थानिवद्रूपातिदेशे एव तत्र एता जे घ्रियते देध्वीयते इति प्रयोजन सिद्धिर्भवति इत्युक्तं महाभाष्ये। कथमनेन सा परिभाषा कार्यमनुभवन् इत्यंश विशिष्टात् ध्वन्यते इति चेत् एवम्। अत्र उद्धृते भाष्ये ईघ्राधमोः इति ईत्वे कृते द्विर्वचने चीत्यस्य अप्रवृत्तिः। यदि अजिग्रहणं न स्यात् तदा पूर्वं ईत्वे कृतेपि तेन रूपादिदेशः खलु। घ्री इत्यस्य द्वित्वे कर्तव्ये घ्रा इति रूपादिदेशो भवति। रूपादिदेशे अनन्तरं द्वित्वे अभ्यासकार्येषु कृतेषु ह्रस्वे चुत्वे अनन्तरं दीर्घोकितः इत्यनेव अभ्यास दीर्घे जाघ्रायते इत्यादि अनिष्टरूपम् आपद्येत इति भाष्याशयः। अत्र विचार्यते अस्याः परिभाषायाः अभावे अजिग्रहणसत्त्वेपि द्वित्वनिमित्तः अच् घराघटकः आकारः तन्निमित्तकः अजादेशः ईघ्राधुमोः इति ईत्वादिदेशः। घराघटकः आकारः इत्युक्ते सः कार्यी अपि निमित्ततया अजादेशं प्रति निमित्ततया यदि स्वीक्रियते घराघटकः आकारः तन्निमित्तकः अजादेशः ईघ्राधमोः इति ईत्वादिदेशः तस्य द्विर्वचने चीति रूपातिदेशात् वादिदेशे पुनः घ्री इति घ्रा इति रूपं प्राप्नोति। अतः तस्य जे घ्रीयते इति प्रत्युदाहरण असंगतिः। अतो ध्वन्यते कार्ये निमित्ततया नाश्रीयते इति। इत्थं स्वीकृतावपि संयङ्गोः इति षष्ठीनिर्देशात् यगन्तस्य कार्यत्वेन न तद्घटकः यकारः कार्यी तस्य निमित्तत्वेन आश्रयेण अभावात् दुर्वचने चीत्यस्य अप्रवृत्तौ जेघ्रीयते इत्यादि सिद्धौ अजिग्रहणं व्यर्थमेव स्यात् इति
यदि शंका भवति तदर्थं समाधानं कार्यमनुभवन् इति विशेषणबलात् तत्र दोषो न भवति। तत्र कथम् इत्युक्ते तत्र इदानीं घरा या इत्यत्र ईत्वस्य यथा यङ् निमित्तः तथा घराघटक आकारोपि निमित्तः एव खलु भवति। यदि कार्ये निमित्ततया आश्रियते तत्र पुनः ईत्वं न स्यात्, परन्तु कार्यम् अनुभवन् कार्ये निमित्ततया नाश्रियते इत्युक्तौ घरा धमा इत्यत्र आकारः कार्यतया निर्दिष्टः कार्यम् अनुभवति इति कृत्वा कार्यम् अनुभवन् कार्ये निमित्ततया द्वित्वनिमित्ततया नाश्रियते। अतः तत्र ईत्वं भवति। द्विर्वचने चेति रूपादिदेशो न रूपादिदेशो वा किमपि न भवति। द्विर्वचने च सूत्रं न प्रवर्तते। अनन्तरं घ्री इति ईत्वं भवति। अनन्तरं द्वित्वादिकार्येषु जेघ्रियते इत्यादि रूपसिद्धिर्भवत्येव इति आ जेघ्रियते देध्मीयते इति प्रत्युदाहरण परिशीलनेन अस्माभिः ज्ञातुं शक्यते महाभाष्यकारस्य मनसि कार्यम् अनुभवन् कार्ये निमित्ततया नाश्रियते इति परिभाषा तत्र वर्तते इति। अतः अत्र कार्यमनुभवन् हि कार्ये निमित्ततया नाश्रियते इति परिभाषा विषये अत्र अनेके अंशाः आरम्भात् प्रभृति बहवो अंशाः अस्माभिः ज्ञाताः। ते अंशाः सम्यक् बुद्धौ धारणीयाश्च सन्ति। एतावता इमं पाठम् अत्र उपसंहरामि। अनन्तरपाठे पुनर्मिलामः। धन्यवादाः।